यो लोकेशादिविश्वं जनयति सकलं यश्चतुर्वर्गबीजम् सद्भक्तेच्छानुरूपं वितरति कृपया वेदवेद्यस्वरूपम् ज्योतिषशास्त्राधिदेवं स्थितिकरणभयुग्वासरार्कादिमूर्ति स्तं वन्दे स्कन्दगौरी गणपतिसहितं श्रीमहाकालमीशम् स्रष्टारोऽपि प्रजानां प्रबलभवभयाद्यं नमस्यन्ति देवा यो ह्यव्यक्तो प्रविष्टः प्रविहितमनसां ध्यानयुक्तात्मनां च बिभ्राणसोमलेखामहिवलययुतं व्यक्तलिङ्गं कपालम् लोकानामधिदेवः स जयतु भगवान् श्रीमहाकलनामा क्रीडाकुण्डलितोरगेश्वरतनूकारादिरूढम्भरा कनुस्वारं कलयन्नकाररुचिराकार कृपार्द्रः प्रभुः विष्णोर्विश्वतनोरवन्ति नगरी हृत्पुण्डरीके वस नोङ्काराक्षरमूर्तिरस्य तु सदा कालोऽन्तकालो सताम् कण्ठच्छविरिति गणैः सादरं वीक्ष्यमाणः पुण्यं यायास्त्रिभुवनगुरोर्धाम चण्डीश्वरस्य धृतोद्यानं कुवलयरजोगन्धिभिर्गन्धवत्या स्तोयक्रीडानिरतयुवति स्नानसिक्तैर्मरुद्भिः अप्यस्मिन् जलधर महाकालमासाद्य कले स्थातव्यं ते नयनविषयं यावदत्येति भानुः कुर्वन् सन्ध्यावलिपटहतां शूलिनः श्लाघनीया मामन्त्राणां फलमविकलं लप्स्यसे गर्जिताना श्रीमहा